श्रीरामस्तिनाथप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी जुषदां कांसोऽस्मितां हिरण्यप्राकारा मार्द्राञ्जुलं तीं तृप्तां दर्पयन्ती पद्मे स्थितां पद्मवर्णां स्वाम्योपक्वये श्रियं चन्द्रां प्रभासां मे साज्वलन्तीं श्रियं लोकेधे वधुष्ठामुदारां त्वां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य त्वां त्वां वृणे आदित्यवर्णे तपसोदी जातौ वनस्पतिस्तवा वृक्षोदा बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च मास्या लक्ष्मीः उपैतु मां देवसकस्कीर्तिश्च मणिनाथः प्रातर्भूतोऽस्मिराश्रेष्ठिं कीर्तिमद्यं ददातु मे शुक्तिमासाम्बलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमुद्यञ्च सर्वान्यन्युतमे गृहात् गन्धद्वारान्तराधृशां नित्यविश्वां करीषिणीम् ईश्वरीं सर्वभूतानां स्वामिहोपक्वये श्रियम् इति श्रीगन्धापान्तो अस्यामेव दासित्यर्थम् श्री भ्रमराम्भादेवतायाः आलय सर्वे भक्तजनानां योग्यतायाः सिद्ध्यर्थम् इति दीर्घसुमङ्गली अनुग्रहप्रसादसिद्ध्यर्थेन इति पस्पोदका स्नानं परिकल्पयामि। ॐ अस्यामेव दूः वाच्या मम देवावन्तुनाय स्वाहा इति प्रज्वालयते नमः इति कुङ्कुमोदकेन स्थामयो भुवस्तानावूर्जेदाधादन महेरणाय चक्षुषे महेषु गन्धिं पुष्टिवर्धनो गुरुवारुगमीव बन्धानामुचो मुक्षेयमामृतात् ॐ त्र्यम्बकं यजामहेषु गन्धिं पातिवेतानं गुरुवारुगमीव बन्धानाः मुत्यो मुक्षेयमामृतात् मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां गन्धिरसि मृत्युर्मे पाहि एथजीवाथग्निः मृत्युं वाक्षये ये मृथाकृतं वादग्निः ये मृतं प्रास्यादेवा अग्निं प्रयन्तुः ये अग्निदत्ताः ये विश्वं प्रायश्चित्तं इमे लोकाः ये मृत्युः अपमृत्युः सर्वदादग्निं प्रयश्यन्तुः मृत्यवे स्वाहा मृत्यवे स्वाहा अपमृत्युञ्जय पूर्णं ददाति मदो यो दानेति गदा ब्राह्मणोपयजमान आयुस्तेजो ददाति सम्राजं च विराजं चाधिश्री राजनो गृहे लक्ष्मीराष्ट्रं धारयतां ध्रुवम् इति कर्पूरनीराजनं नीराजनमुखे सपादेवता अक्षतां समर्पयामि नित्यवस्ताङ्गरीषिणीम् ईश्वरेगं सर्वभूतानां त्वामिहोपह्वये श्रियं श्रेर्मे भजत अलक्ष्मीर्मे नश्यत मनसः काममागोदिं वाचः सत्यमुदीमहे पशूनागं रूपमन्यस्य मये श्रेयतां यजः कर्तमेन प्रजा भूतामहिजं भवगर्भमान् स्वयं वासय मे कुले मातरं पद्ममालिनीम् आपस्तुजन्तु सिक्तानि चक्रेवतयति विश्रुताः विदगस्ते स्वयपुत्रा स्वयं गृरेव देवता पद्मालिनी पद्मभूरु पद्माक्षी पद्मशम्भवे त्वम्भां भजस्वा पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायि च गोदायि धनदायि महाजनी धनं मे दिशतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यम् अश्वश्राजा विघोरदम् प्रजानां भवति माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमेश्वरी चन्द्रसूर्याग्नि सर्वाभां श्रीमहालक्ष्मीमुपास्महेत अस्यामेवावुपदिश्यति इति श्री गन्धोदकस्नानं परिकल्पयामि। गन्धापान्तु योदानेति गदाः ब्राह्मणो बहारति एकथैव यजमानायुस्तेजो दधाति सम्राजं च विराजं चाभिश्रेयाजनो गृहे लक्ष्मीराष्ट्रं धारयतां ध्रुवम् श्रीनन्दीश्वरस्वामिनः श्री भ्रमराम्भासमेतमल्लिकार्जुनस्वामी देवतायै नमः। आनन्दकर्पूरदिव्यमङ्गलनीराजनं परिकल्पयामि नीराजनमुखे
शापदेवताक्षतां समर्पयामि। हर नमः पार्वतीपतये हर हर महादेव शंभो शंकरा हर। ये देव्या शान्ता पृथिवी शान्तिरापशान्ति वनस्पतयः शान्ति रश्मस्यान्ति कृष्णस्यान्ति वोषाधयस्यान्तिरापस्यान्ति अग्निस्यान्ति सूर्यस्यान्ति चन्द्रमास्यान्ति आपस्यान्ति वग्निस्यान्ति येदग्निं त्वा शान्ति विश्वकर्माणया शान्ति दग्निं प्राशान्ति रापवुन्दन्तु शान्तिदग्निं प्रयादेः इमं शान्तिं प्रयश्चन्तुः येदग्निः प्रायश्चित्तम् इति अग्निं प्रयाप्यानन्दरायाय गर्भस्वमोदे रात्रौत्तममहर्भवति गर्भस्याप्येजित्ये नेवाप्नोति सर्वं जगति। नन्दीश्वरस्वामिनः श्रीभ्रमराम्भासमेत मल्लिकार्जुनस्वामिनः आनन्दकर्पूरनीरानीराजनमुखे सपदेवता अक्षतां परिकल्पयामि इति नीराजनम् अभिमन्त्रयेत्। रक्षतां हर नमः पार्वतीपतये हर हर महादेव शंभो शंकर हर।